अकर्मचर्मय सबुद्धिमुष्यु सयुक्त कृष्ण कर्म कृदो ये सर्वे सरंभा काम संकल्पवर्जिता तमाहु पंडित बुधा त्यक्ता कर्मफला నిచతృప్ నిరాశ్రయణ్యభిప్రవృత్తో నైకించిత్ కీరీశీచిత్మాత్యసర్వరిగ్రహ శారీరం కవలం కర్మ కిల్దం కీర్దం యద్వసంతు दुन्दाती च विमच्छरा समसिद्धौ सिद्धौ च कृत्वा दिनाने भज्यता गतसंगस्य मुक्तस्य ज्ञानावस्थित चेतसः यज्ञयातेदकर्म समग्रं प्रविद्यते ब्रह्मापणं ब्रह्माविह ब्रह्माग्रौ ब्रह्माउदम् ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्मग्नावपरे यज्ञं यज्ञेनैवोपजुह्वते श्रोत्रादीन्द्रियाण्ये समेवापिषु जुह्वते शब्दादीन्निषया इन्द्रियाग्निषु जुह्वती सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसम्यगयोगौ ज्ञानदीपिते द्रवे ज्ञास्तपोयज्ञायुगयज्ञास्तदापरे स्वाध्यायज्ञानयज्ञश्च यतयः संसितव्रताः അപാനേ ജുഹതി പ്രാണം പ്രാണേ അപാനം പ്രണേ അപനം തധാദേണപാന പ്രണാമപരാണേ നിയതാ പ്രാണേഷ ജുഹേത്തെ യോ വിജോ യക്ഷതകൾമസാ यज्ञष्टां मृतभुजोऽयां तिब्रह्मसनातनं नायं लोकोऽस्य यज्ञस्य कुतोस्य कुलसप्तमः एवं बहुविधा यज्ञा वितथा ब्रह्मणो मुखे कर्मजां विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयां द्रव्यमया ज्ञानयज्ञपदं सर्वं कर्म अखिलं पार्थ ज्ञाने परिसमाप्य